वंदे भारतमातरं। 500 वर्षाणां दास्यशृङ्खलाः विच्छिद्य न्यायमार्गेण गत जनवरी मासस्य 22तमे दिनाङ्के श्री अयोध्यायां निर्मिते भव्यमन्दिरे श्रीरामस्य प्राणप्रतिष्ठाम् अवलोकितवन्तः वयं सर्वे भाग्यशालिनः भारतीयाः। प्राणप्रतिष्ठासमारोहस्य अनन्तरं प्रप्रथमतया आगामिनि 17तमदिनाङ्के अस्मिन् मासे एप्रिल् मासस्य 17तमदिनाङ्के अर्थात् परश्वः श्रीरामजन्मदिनोत्सवस्य अवसरः। एतत् पुरस्कृत्य अधिकारिभिः विशेषकार्यक्रमाः आयोजिताः सन्ति। तेषु विशिष्टकार्यक्रमः वर्तते श्रीबालरामस्य सूर्यकिरणतिलकधारणमिति व्यवस्था। अर्थात् सूर्यकुलसम्भूतः स्वजन्मतिथौ सूर्यकुलतिलको भूत्वा विराजते। सूर्यकिरणाः तन्मूर्तेः ललाटम् अलङ्कुर्वन्ति तस्मिन् दिने। एतदर्थं शास्त्रज्ञाः रामजन्मभूमिन्यासस्य अधिकारिभिश्च सम्भूय इदमलौकिकं दृश्यम् अस्माकम् अक्षिसात् भवतु इति सङ्कल्प्य एतदर्थं परीक्षणानि कृत्वा सिद्धाः सन्ति। अस्यां प्रक्रियायाम् आदौ सूर्यकिरणाः दर्पणत्रयेण त्रिषु दिक्षु विकीर्य तान् पित्तलनालिकामाध्यमेन लेन्स् द्वारा कान्तिपुञ्जवक्रीकरणप्रक्रियया दिनकरस्य दिव्यांशुधारा रघुकुलतिलकस्य ललाटम् अलङ्कुर्य तथा कुर्युः। अस्य अलौकिकदृश्यस्य विविधदृश्यमाध्यमेषु प्रत्यक्षप्रसारो तस्मिन् दिने भवति। अतः सर्वे तं दिव्यदृश्यं वीक्ष्य धन्या भवेम। जय हिन्द।